अथ तृतीयोध्याय भक्तिकष्टनिवर्तनं नारदो वाच ज्ञानयज्ञं करिष्यामि शुकशास्त्रकथोज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः यत्र कार्यो महायज्ञस्थलं तद्वाच्यतामिह महिमाशुकशास्त्रस्य वक्तव्यो वेदपरागैः क्रियद्भृद्दिवासैश्राव्या श्रीमद्भागवती कथक को विधिस्तत्र कर्तव्यो ममेदं वदतामितः कुमाराऊचुः शृणु नारद वक्ष्यामो विनम्राय विवेकिने गंगाद्वार समीपं तु तटम् आनंदनामकम् नाना ऋषिगणै जुष्टं देवसिद्धनिषेवितं नानातरुलताकीर्णं नवकोमलवालुकं रम्यमेकान्तदेशस्थं हैमपद्मसुशोभितं यत्समीपस्थजीवानां वैरं चेतसि न स्थितम् ज्ञानयज्ञस्त्वया तत्र कर्तव्यो हि अप्रयत्नतः अपूर्वारसरूपा च कथा तत्र भविष्यति पुरस्थं निर्बलं चैव जरा जीर्णकलेवरं तद्वयं च पुरस्कृत्य भक्ति तत्रागमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत् कथा शब्दं समाकर्ण्य तत्रिकं तरुणायते सूतो वाच एवमुक्त्वा कुमारस्थे नारदेन समं ततः गंगातटं समाजग्मु कथापानाय सत्वर यदा यदास्तडं ते तु तदा कोलाहलो अपि अभूत् भूर्लोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवत पीयूषपानाय रसलम्बटाः धावन्तो अपि आययुर्सर्वे प्रथमं ये च वैष्णवाः भृगुर्वसिष्ठच्यवनश्च गौतमो मेधातिधीर्देवलदेवरातौ रामस्तथा गाधिसुतश्च शाकलो मृगण्डो पुत्रात्रिजमिपरादाः योगेश्वरो व्यासवराशरौ च छायाशुकोजाजलिजन्मुख्याः सर्वेऽप्यमी मुनिगणाः सह पुत्रशिष्या स्वस्त्रीभिरायुरदि प्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रस्तन्त्राः समूर्तयः दशतप्तपुराणानि षट्शास्त्राणि तथा आययुः गङ्गाद्या सरितस्तत्र पुष्करादिस्सरांसि च क्षेत्राणि च दिशः सर्वा दण्डकादिवनानि च नगादयो ययुस्तत्र देवगन्धर्वकिन्नराः गुरुत्वा तत्र नायातान् भृगुर्सम्बोध्य चानयत् दीक्षिता नारदेनाथदत्तम् आसनमुत्तमं कुमारा वन्दिताः सर्वैर्निषेदुर्कृष्णतल्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुख्यभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणास्तदन्यत्र दिवौकस वेदोपनिषदो अन्यत्र तीर्थान्यत्र स्त्रियो अन्यतः जयशब्दो नमः शब्दः शङ्खशब्दस्तथैव च चूर्णराजा प्रसूनानां निक्षेप सुमहानभूत् विमानानि समारुह्य कियन्दो देवनायकाः कल्पवृक्षप्रसूनैस्थान् सर्वांस्तत्र समाकिरन् सूत उवाच एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुचिरे स्पष्टं नारदाय महात्मने कुमाराऊचुः अथ ते संप्रवक्ष्यामो महिमाशुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिर्करतले स्थिता सदा सेव्या श्रीमत्
भागवती कथायस्याः श्रवणमात्रेण हरिश्चित्तं समाश्रयेत्। ग्रंथो अष्टादश साहस्रो द्वादश स्कंधसंहितः परीक्षिच्छुक संवाद श्रृणु भागवतम च तत् तावत् संसार चक्रे अस्मिन् भ्रमते अज्ञानतः पुमान् यावत् कर्णगता नास्ति शुकशास्त्रकथाक्षणम् किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहै एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति। कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च शुकशास्त्रकथायाश्च कलां न अर्हन्ति षोडशीं तावत् पापानि देहे अस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गङ्गा न गया काशी पुष्करं न प्रयागकं शुकशास्त्रकथायाश्च फलेन समतां नयेत्। हरे कृष्णा।